My name is Adya. I'm studying in class 3. My mother name is Geetu and my father name is Sanjay. My teacher name is Purnima ma'am. Om Shri Krishnaya Paramatmane Namaha. अथ तृतीयोऽध्यायः कर्मयोगः. अर्जुन उवाच ज्यायसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम्। श्रीभगवानुवाच लोकेऽस्मिन् विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिना न कर्मणामनारम्भात् नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यसनादेव सिद्धिं समधिगच्छति नैकश्चित् क्षणमपि जातु तिष्ठत्य कर्मणः कर्मकृत कार्यते ह्यः कर्म सर्वः प्रकृतिजैर्गुणैः कर्मेन्द्रियाणि संयम्य आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः समुच्यते। यस्विन्द्रियाणि मनसा नियम्य लभतेऽर्जुन कर्मेन्द्रियैः कर्मयोगम् असक्तः स विशिष्यते। नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः शरीरयात्रापि न प्रसिद्ध्येत कर्मणः यज्ञात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर सह यज्ञाः प्रजा सृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रसविष्यद्वम् एष वो सृष्टकामधुक् देवान् भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परमवाप्स्यत इष्टान् भोगान् कि वो देवाः दास्यन्ते यज्ञभाविताः तद्दानप्रदायैभ्यः यो भुङ्क्तेस्तेन एव सः तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर योगं सः प्रज्ञशिष्टाशिनः सन्ति यज्ञशिष्टाशिनः सन्तः भुञ्जन्ते सर्वकिल्बिषैः यज्ञशिष्टाशिनः सन्तः मुच्यन्ते सर्वकिल्बिषैः भुञ्जते ते त्वगं पापाः ये पचिन्त्यात्मकारणात् अन्नात् भवन्ति भूतानि पर्जन्यादन्नसम्भवः यज्ञात् भवति पर्जन्यः यज्ञः कर्मसमुद्भवः कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवं सत्त्वात् सञ्जायते ज्ञान तस्मात् सर्वगतं ब्रह्म तस्मात् सर्वगतं ब्रह्म नित्यं प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तयति ह्यः अगायुरिन्द्रिया रामः मोघं पात स जीवति अशास्त्ररदिरेव स्यात् यस्त्वात्मरतिरेव स्यात् यस्त्वात्मरतिरेव स्यात् आत्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते नैव तस्य कृतेनार्थः न कृतेनेह कश्चन न चास्य सर्वभूतेषु कश्चित् तथव्यपाश्रयः तस्मादसक्तः सततं कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति पुरुषः कर्मणैव हि संसिद्धिम् आस्थिता जनकानयः लोकसङ्ग्रहमेवापि सम्पश्चन् कर्तुमर्हसि यद्यदाचरति श्रेष्ठः
तदेवेतरो जनः स यत्प्रमाणं पुरुते लोकस्तदनुवर्तते न मे पाथास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानवाप्तमवाप्तव्यं वर्त एव च कर्मणि यदि अहं न वर्तेयम् जातु कर्मण्यतन्द्रितः जातु कर्मण्यतन्द्रितः मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः उत्सीदेयुरिमे लोकाः न कुर्यां कर्म चेदहं शङ्करस्य च कर्ता स्याम् उपहन्याम्निमाः प्रजाः सक्ताः कर्मण्य सक्तः कर्मण्य विद्वांसः यथा कुर्वन्ति भारत कुर्याद्विद्वांस्तथा सक्तः चिकीर्षुर्लोकसङ्ग्रहं न बुद्धिभेदं जनयेत् अज्ञानां कर्मसङ्गिनां जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन् प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कारविमूढात्मा तत्तामिति मन्यते तत्त्ववित्तु महाबाहो गुणकर्मविभागयोः गुणा गुणेषु वर्तन्ते इति वत्मा न सज्जते प्रकृते गुणसम्मूढाः सज्जन्ते गुणकर्मसु सज्जन्ते गुणकर्मसु तान् कृत्स्नविदो मन्थाः कृत्स्नविन्न विचालयेत् मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निराशीर्निर्ममो भूत्वा युध्यस्व विगतत्वरः एमे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो न सूयन्तः मुच्यन्ते तेऽपि कर्मभिः चरति पूरुषः नानुतिष्ठन्ति मे मत्तं सर्वज्ञानविमूढांस्ताम् विध्येनमिगवैरिणं विधिनष्टानचेतसः सदृशं चेष्टते स्वस्याः प्रकृते ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रहः किं करिष्यति इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ तयोर्मवशमागच्छेत् तौ ह्यस्य परिपन्थिनौ श्रेयान् स्वधर्म्यो विगुणः परधर्मास्वनुष्ठितान् स्वधर्मे निगणम् श्रेयः परधर्मो वराभयः भयावहः अर्जुन उवाच अत केन प्रयुद्धोऽयं पापं चरति पूरुषः अनिच्छन्नपि वाष्णेय बलादिव नियोजितः श्रीभगवानुवाच काम एष क्रोध एषः
काम एष क्रोध एष रजोगुण रजोगुणसमुद्भवः महाशनो महापात्मा विध्येन विध्येन मिगवैरिणम् भूमेन क्रियते वह्निः तथा यथादर्शो मलेन च त्वथोल्बेनाहृतो गर्भः तथा तेनेदमावृतं ज्ञान एतेन आवृतं नाट् आवृतम् आवृतम् आवृतं ज्ञानवेतेन ज्ञानिनो नित्यवैरिणाम् कामरूपेण कामरूपेण कौन्तेय दुष्पूरेण नलेन च इन्द्रियाणि पराण्याहुः इन्द्रियाणि मनोबुद्धिः इन्द्रियेभ्यः परं मनः प्राणन अस्याधिष्ठानमुच्यते अस्याधिष्ठानमुच्यते सेकेनिन्द्रियाणि मनोबुद्धिः अस्याधिष्ठानमुच्यते एतैर्विमोह यद्देशः एतैर्विमोह यद्देशः ज्ञानमावृत्य ज्ञानमावृत्य देहिनम् तस्मात् तस्मात्त्वमिन्द्रियाण्यादौ नियम्य भरतर्षभ पाप्मानं आत्मानं प्रजहिह्येनं विज्ञाननाशनम् इन्द्रियाणि पराण्याहुः इन्द्रियाणि पराण्याहुः इन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिः मनसस्तु परा बुद्धिः यो बुद्धेः परतस्तु सः एवं बुद्धेः परं बुद्ध्वा संसद्ध्यात्मानलेन च नमात्मना संसद्धात्मानमात्मना जहि शत्रुं महाबाहो जहि शत्रुं महाबाहो कामरूपं दुरासदम् कामरूपं दुरासदम् చేదండి ఓం తత్సదితి श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयोऽध्यायः గుడ్ నాన్న రికార్డింగ్